ओम ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनाञ्चकराङ्गुल्यः कौबेरेण जनाधिका स्वाहा ओम तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा न जनत्रितजञ्जज्ञे तथा पावकतेजसा स्वाहा ओम ध्रुवौ सन्ध्ययोस्तेजश्रवणा वैरस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा स्वाहा ओम ततः समस्त देवानां तेजो राशि समुद्भवां तां विलोक्यमुदं प्रापुरमदा महिषाभिधा स्वाहा ओम ततो देवा तदुस्तस्यै स्वानि स्वान्यायुधानि च शूलं शूलाद्भिश्रुष्य ततो तस्यै पिनाकधृक् स्वाहा ओम चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणशक्तिं ददौ तस्यै हुताशनः स्वाहा ओम मारुतो दत्तवान् शापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः स्वाहा ओम तदौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमोदण्डं पाशं चामुपदिग्ददौ स्वाहा ओम प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलं समस्तरोमकूपेषु जलरश्मीन् दिवाकरः स्वाहा ओम ज्ञानस्य दत्तवान्